जातस्य ध्रुवकुल एव तुङ्ककीर्ते अङ्कस्य व्यजनिसुतः स वेन नामा यद्दोषं व्यतितमति स गतोऽभू पापोऽक्षितितलपालनायेन पौराद्यैरुपनिहित कठोरवीर्य सर्वेभ्यो निजबलमेव सम्प्रशम् भूचक्रे तव यजनान्यौसि सम्प्राप्ते हितकथनाय तापसौखे मत्तो न्यो भुवनपतिर्न कश्चने त्वन्निन्दावजनपरो मुनीश्वरैस्तैः शावाग्नौ शलवदशामना ീരുമുന്ദ്രമാത്രാ ചിരപരിരക്ഷിതേ തരിമതിദണ്ഡേ പരിമിതിത്തെ ത്മാവിശി विख्यातप्रदुरिदितापसोपदिष्टै सुद्यै परिणुतभावि भूरि वीर्य वेनार्त्या कवलितसम्पदं धरित्री आक्रान्तां निज समामकार्षी भूयस्तां निजकुलमुख्यवल्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीन्नभिलषितानि यानि तानि स्वच्छन्दम् सुरभितनो मधुदुहस्त्वम् आत्मानं यजति मकैस्त्वयित्रधाम मे शततमवाचिमेतया स्पर्धालुशतमक इत्यचवेषो हृद्वाशं तपतनया पराजिदो देवेन्द्रं मुकुरिति वाचिनं हनन्तं वक्नुवरमण्डले जुहूषौ रुन्थाने कमलभवे क्रतो समाप्तौ साक्षात्त्वं मधुरिपुमैक्षधा स्वयं तद्दत्तं वरमुपलभ्य भक्तिमेकाम् कथाविदे सत्रस्तं मुनिमगं हितानिशंसन् ऐक्षिष्टाः सनकमुखान्मुनि पुरस्ता वित्तानं सनकमुखोदितं ददान स्वात्मानम् स्वयमगमो पृथुवपुरीश सत्वरं पृथुबहुरीश सत्वरमुकौखं प्रशमय माददेघवासु